श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् एकोनविंशं दशकं प्राचेतसकथानुवर्णनम्। पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव। पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम्। तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम्। स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्न तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदः प्रदर्शितात्मा भवदात्मदाययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान् तावदयाचतामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदाम् अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् वृथा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोऽभिरेमिरे अवाप्य दक्षञ्च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीशवातालय नाथ पाहि माम्। इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।